శ్రీగురుభ్యో నమః. జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవముపాస్మహే. తర్కభాషాయాం ఇదానీం అనుమాన ప్రమాణ నిరూపణం. అథ అనుమానం నిరూప్యతే. లింగపరామర్శో అనుమానం येन हि अनुमीयते तदनुमानं लिंगपरामर्शेन च अनुमीयते अतः लिंगपरामर्शो अनुमानं तच्च धूमादिज्ञानम् अनुमितिं प्रति कारणत्वात् आग्नेयादिज्ञानम् अनुमितिः तत्करणं धूमादिज्ञानम्. इति ग्रन्थभागः. एतावत्पर्यन्तं प्रत्यक्षं निरूपितं. प्रमाणानि चत्वारि इति आरभ्य प्रत्यक्ष अनुमान उपमान शब्दभेदेन तेषां विभागं कृत्वा तत्र आद्यं प्रमाणं प्रत्यक्षं सविस्तरं सविकल्पकनिर्विकल्पकभेदेन च प्रतिपाद्य इदानीं द्वितीयं प्रमाणम् अनुमानं निरूपयति. अनुमानम् इत्युक्ते तस्मिन् पदे एव अयमर्थः वर्तते. प्रत्यक्षाश्रितमिदम् इति. मानम् इत्युक्ते प्रमाणम्, अनुमानम् इत्युक्ते अनुसृत्य जायमानं प्रमाणम् इत्यर्थः. प्रत्यक्षम् आश्रित्य तदनन्तरं जायमानम् अप्रत्यक्षस्य ज्ञानं यद्भवति तत् अनुमानम् इत्युच्यते. तदत्र निरूप्यते. प्रत्यक्षेण अप्रत्यक्षस्य ज्ञानम् अनुमानं. तत् अनुमितिजनकम्. अनुमितिः इति ज्ञानम्, अनुमानम् इति प्रमाणम्. प्रत्यक्षम् इति ज्ञानं तस्य इन्द्रियसन्निकर्षः कारणम्. अतः इन्द्रियसन्निकर्ष एव प्रत्यक्षप्रमाणम्. तेन जायमानं ज्ञानमपि प्रत्यक्षम्. अत्र अनुमानं प्रमाणं, तेन जायमानं ज्ञानम् अनुमितिः. इत्युक्ते पर्वतो धूमवान् वह्नेः नास्ति, पर्वतो वह्निमान् धूमात् इति यदस्ति तस्यैव अनुमितिः. तज्जनकम् अनुमानम् इत्यर्थः. अत्र पर्वते धूमः दृश्यते, वह्निस्तु न दृश्यते. कुत्रचित् पर्वतस्य पश्चाद्भागे वा अथवा निम्नभागे वा वर्तमानः वह्निः न ज्ञायते, परं तेन वह्निना जायमान धूमस्तु दूरात् दृश्यते. तत् धूमं दृष्ट्वा सामान्यतः धूमस्य कारणं वह्निः इति कृत्वा विना वह्निं धूमो न जायते इति ज्ञानेन धूमदर्शनेन वह्नेः ज्ञानं भवति. परन्तु तत्र धूमः दृश्यते, वह्निस्तु न दृश्यते. धूमदर्शनेन पर्वते धूमो वर्तते इति कृत्वा पर्वतो धूमवान् इत्येव ज्ञानं जायते. तद् प्रत्यक्षं ज्ञानं.
तदनन्तरम् अप्रत्यक्षस्य धूमकारणीभूतस्य वह्नेः अपि ज्ञानं भवति। अदृष्ट्वा अपि पर्वते वह्निरस्ति इति अस्माभिः ऊहितुं शक्यते। तदेव अनुमितिः इत्युच्यते। तादृशज्ञानं पर्वतो वह्निमान् इति ज्ञानं। पर्वते वह्निम् अदृष्ट्वा पर्वते वह्निरस्ति इति यज्ञानं जायते, गृह्यते, तदेव अनुमितिः इत्युच्यते। पर्वतः वह्निमान् इति। तस्य कारणं किम् इत्युक्ते दृश्यमानधूमः, प्रत्यक्षतः गृह्यमाणधूमः तस्य कारणम्। एवञ्च पर्वतो धूमवान् इति ज्ञानेन पर्वतो वह्निमान् इति ज्ञानम् ऊह्यते। तस्यैव अनुमितिः इति नाम। तत्र कथं पर्वते वह्निः अनुमीयते इत्युक्ते धूमेन। एवञ्च धूमः तत्र लिङ्गम् इत्युच्यते, हेतुः, कारणं। तेन प्रत्यक्षतः गृहीतेन कारणेन, हेतुना, लिङ्गेन अप्रत्यक्षस्य वह्नेः ज्ञानं भवति। वह्निः पर्वते वर्तते, वह्निमान् पर्वतः इति ज्ञानं जायते। एवञ्च तादृशज्ञानं प्रति किं कारणम् इत्युक्ते धूमः इति ज्ञानं कारणं। धूमात् इति हेतुः भवति। एवञ्च पर्वतो वह्निमान् धूमात् इति अनुमानम् इत्युच्यते। तस्यैव अत्र निरूपणं करोति। किमर्थं धूमदर्शनेन तत्कारणीभूतस्य अप्रत्यक्षस्यापि वह्नेः ज्ञानं भवति इत्युक्ते तत्र तयोः सम्बन्धः वर्तते। धूम अग्न्योः कश्चन सम्बन्धः वर्तते, स च स्वाभाविकः सम्बन्धः। यदि यत्र यत्र धूमः भवति तत्र तत्र वह्निः भवति इति कश्चन सम्बन्धः ज्ञायते। स सम्बन्धः व्याप्तिरित्युच्यते। तेन व्याप्तिज्ञानेन धूमदर्शनात् धूमे व्याप्तिं गृहीत्वा धूमः व्याप्यः, व्याप्तिविशिष्टः। केन व्याप्यः? वह्निना व्याप्यः। एवञ्च प्रथमं पर्वते धूमं दृष्ट्वा पर्वतो धूमवान् इति ज्ञानम्। अनन्तरं स धूमः वह्निजन्यः इति कृत्वा यत्र वह्निर्भवति, यत्र धूमो भवति तत्र अवश्यं वह्निना भवितव्यम् इति कृत्वा धूमकारणीभूत वह्नेः ज्ञानम् अनुमीयते। तद् धूमस्य वह्नेश्च वर्तमान स्वाभाविक सम्बन्धवशात् स सम्बन्ध एव व्याप्तिरित्युच्यते। सा व्याप्तिः धूमे वर्तते। वह्नेः व्याप्तिः धूमे वर्तते। एवञ्च धूमः वह्निव्याप्यः। पूर्वं वह्निमान् इति ज्ञानार्थं पर्वते धूमं दृष्ट्वा पर्वतः धूमवान् इति ज्ञानम्। अनन्तरं स धूमः वह्निव्याप्यः इति ज्ञानम्। अनन्तरं वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानं। तेन ज्ञानेन पर्वतः वह्निमान् इति अप्रत्यक्षस्यापि वह्नेः ज्ञानं भवति। तदेव अत्र अनुमितिरित्युच्यते। तत्कारणं हेतुः, हेतुज्ञानं, तत्र हेतौ वर्तमानव्याप्तिज्ञानं, स च हेतुः पर्वते वर्तते इति च ज्ञानम्। इदानीं पर्वतः वह्निमान् धूमात् इत्यत्र प्रत्यक्षः धूमः हेतुः भवति। तेन गृह्यमाणः
अप्रत्यक्षः वह्निः इदानीम् अस्माभिः साध्यते। यतः धूमं दृष्ट्वा धूमो अस्ति पर्वते तत्कारणीभूतः वह्निः अस्ति वा न वा इति संशयः। एवञ्च यस्य संशयः भवति सः साध्यते। एवञ्च पर्वते वह्नेः साक्षात् अदर्शनात् वह्निः साध्यते। वह्निः साध्यः। कुत्र साध्यते? पर्वते साध्यते। एवञ्च पर्वते वह्निः अस्ति वा न वा इति संशयः अस्ति इति कृत्वा यत्र साध्यस्य संशयः भवति सः पक्षः इत्युच्यते। एवञ्च पर्वतो वह्निमान् धूमात् इत्यत्र पर्वतः पक्षः, वह्निः साध्यः, धूमः हेतुः। इदानीं हेतोः धूमस्य च वर्तमानः स्वाभाविकः सम्बन्धः व्याप्तिः इत्युच्यते। तेन व्याप्तिज्ञानेन धूमदर्शनात् अनन्तरं वह्निव्याप्यो धूमः इति ज्ञानं पूर्वम् अपरत्र महानसादिषु गृहीतं स्मर्यते। तदनन्तरं पर्वते धूमो वर्तते इति पक्षधर्मताज्ञानम् इत्युच्यते। पक्षः पर्वतः, पर्वते सा हेतुरस्ति इति ज्ञानं पक्षधर्मताज्ञानम् इत्युच्यते। एवञ्च वह्निः अप्रत्यक्षः तथापि धूमदर्शनात् इदानीं गृह्यते। तस्य धूमस्य केवलम् अयं धूमः इति नास्ति, पर्वते धूमः इत्येव नास्ति, पर्वते वर्तमानो धूमः वह्निना व्याप्यः इति ज्ञानं स्मर्यते। कथमित्युक्ते कश्चन पुरुषः प्रतिदिनं पाकशालायां महानसे वह्निं पश्यति, वह्निः धूमं जनयति इति जानाति। तेन धूमः वह्निना जायते। एवञ्च महानसे धूमो वर्तते, एवञ्च सः वह्निजन्यः इति जानाति। तदनन्तरम् अपरत्रापि धूमं पश्यति महानसे, तत्रापि वह्निं पश्यति। एवञ्च धूमसहचरितवह्नेः सर्वथा तत्र तत्र दर्शनात् भूयो दर्शनेन अनेक पर्याय दर्शनेन यत्र धूमः भवति तत्र अवश्यं वह्निर्भवति, तत्कारणीभूतः वह्निः भवति इति क्रमशः जानाति। एवञ्च यत्र यत्र धूमः तत्र तत्र वह्निः इति यज्ञानं भवति तदेव व्याप्तिज्ञानम् इत्युच्यते। एवम् अपरत्र महानसादिषु गृहीतं व्याप्तिज्ञानं पर्वते धूमदर्शनेन पर्वतो धूमवान् इति ज्ञानेन सह अयं धूमः वह्निना व्याप्यः, वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानं जायते। प्रथमं धूमवान् इति ज्ञानं, पर्वतो धूमवान् इति ज्ञानम्, अनन्तरम् अयं धूमः वह्निव्याप्यः इति व्याप्तिस्मरणं, तदनन्तरं वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानम्। इदानीं वह्निव्याप्यो धूमः इति ज्ञानं व्याप्तिज्ञानं, धूमवान् पर्वतः इति ज्ञानं पक्षधर्मताज्ञानं, व्याप्तिविशिष्टपक्षधर्मताज्ञानं यद्भवति इत्युक्ते व्याप्तिज्ञानं पक्षधर्मताज्ञानम् उभयं मिलित्वा परामर्शः इत्युच्यते। एवञ्च तृतीयं ज्ञानं परामर्शज्ञानं। प्रथमज्ञानं धूमज्ञानम्, अनन्तरं धूमस्य वह्निव्याप्यो धूमः इति व्याप्तिज्ञानं, तदनन्तरं तदुभयं मिलित्वा वह्निव्याप्यो धूमः धूमवान् पर्वतः, एवञ्च वह्निव्याप्य धूमवान् पर्वतः
इति विशिष्टज्ञानं जायते। उभयज्ञानं मिलित्वा विशिष्टज्ञानं जायते। तदेव ज्ञानं परामर्शः इत्युच्यते। कस्य परामर्शः? हेतोः परामर्शः, लिङ्गस्य परामर्शः, धूमस्य परामर्शः। तेन लिङ्गपरामर्शेन पर्वतः वह्निमान् इति ज्ञानं जायते। तज्ज्ञानम् अप्रत्यक्षं सदपि प्रमाणं भवति। एवञ्च पर्वतो वह्निमान् इति ज्ञानम् अनुमितिः, तस्य कारणं धूमः इति कृत्वा पर्वतो वह्निमान् धूमात् इति ज्ञानम् अनुमानं। तत्र कः विषयः इत्युक्ते लिङ्गस्य परामर्शः क्रियते। लिङ्गं नाम हेतुः, अत्र हेतुः धूमः, तस्य परामर्शः क्रियते। कीदृशपरामर्शः? अयं धूमः अस्मिन् पर्वते वर्तते, परम् अत्र पर्वते वह्निः अस्ति वा न वा इति सन्देहे जायमाने महानसे धूमो दृष्टः, वह्निरपि दृष्टः। एवञ्च यत्र यत्र धूमो दृश्यते तत्र तत्र अवश्यं वह्निना भवितव्यम् इति कृत्वा धूमस्य वह्नेश्च सहजसम्बन्धः वर्तते, स्वाभाविकसम्बन्धः वर्तते। कारणान्तरं विना यः सम्बन्धः भवति स सम्बन्धः स्वाभाविकसम्बन्धः इत्युच्यते। एवञ्च स्वाभाविकसम्बन्ध एव व्याप्तिः। तस्य आकारः कः? यत्र यत्र हेतुः तत्र तत्र साध्यम् इति। यत्र यत्र धूमः तत्र तत्र वह्निः इति यज्ञानं भवति तद्व्याप्तिज्ञानम् इत्युच्यते। व्याप्तिज्ञानात् अनन्तरम् अपरत्र धूमदर्शनेन अयं धूमः वह्निव्याप्यः इति ज्ञानं, तदेव व्याप्तिज्ञानं। तदनन्तरम् अयं व्याप्यो धूमः अस्मिन् पर्वते वर्तते, पक्षे वर्तते इति ज्ञानं पक्षधर्मता। इदानीम् उभयज्ञानं मिलित्वा वह्निव्याप्यो धूमः इति व्याप्तिज्ञानं, धूमवान् पर्वतः इति पक्षधर्मताज्ञानम्, उभयमपि मिलित्वा एकज्ञानं भवति, वह्निव्याप्य धूमवान् पर्वतः इति। स च परामर्शः इत्युच्यते। व्याप्तिविशिष्ट पक्षधर्मताज्ञानं परामर्शः। तेन अनुमितिः उत्पद्यते। पर्वतो वह्निमान् इति। अनेन किं जातं? प्रत्यक्षेण धूमेन अप्रत्यक्षस्य तत्कारणीभूतस्य वह्नेः ज्ञानं भवति। एवञ्च धूमज्ञानमत्र प्रत्यक्षं, तेन जायमानं पर्वतो वह्निमान् इति ज्ञानम् अप्रत्यक्षं, तदेव अनुमानम् इत्युच्यते। तदत्र निरूप्यते। अथ अनुमानं निरूप्यते इत्युक्त्वा लिङ्गपरामर्शो अनुमानं। लिङ्गस्य हेतोः परामर्शः इत्युक्ते व्याप्तिज्ञानसहकृतपरामर्शज्ञानेन अनुमानं, तदेव अनुमानम् इत्युच्यते। व्याप्तिज्ञानं पक्षधर्मताज्ञानं मिलित्वा यस्मिन् हेतौ गृह्यते स एव लिङ्गपरामर्शः इत्युच्यते। लिङ्गस्य हेतोः परामर्शः। इदानीं दृश्यमानो धूमः पूर्वमस्माभिः महानसादावपि दृष्टः, वह्निना सहचरितः इति यज्ञानं भवति तदेव व्याप्तिज्ञानम्। इदानीं पर्वते वर्तते इति ज्ञानं पक्षधर्मताज्ञानम्, उभयं मिलित्वा यज्ञानं तृतीयं ज्ञानं जायते तत् लिङ्गपरामर्श इत्युच्यते। तदेव अनुमानम्। येन हि अनुमीयते तदनुमानम्। अनुमानं नाम किं? येन अनुमीयते कश्चन पदार्थः न प्रत्यक्षतो गृहीतः, इदानीम् अनुमीयते, ऊह्यते। कथमिति? केन कारणेन? प्रत्यक्षेन कारणेन। तेन प्रत्यक्षं यत् कारणं भवति तस्य व्याप्तिविशिष्टपक्षधर्मताज्ञानं यद्भवति मिलित्वा जायमानं परामर्शः इत्युच्यते। स परामर्श एव अनुमानम् इत्युच्यते। लिङ्गपरामर्शेन च अनुमीयते, अतः लिङ्गपरामर्शो अनुमानम्। तच्च धूमादिज्ञानम्। एवञ्च पर्वतो वह्निमान् धूमाद् इत्यत्र किम् अनुमानम् इत्युक्ते धूमपरामर्शः। तच्च धूमादिज्ञानं।
तदेव अनुमितिं प्रति कारणम् अनुमितिं प्रति कारणत्वात् धूमस्यैव पर्वते वह्नि अनुमापकत्वात् यतः धूमः प्रत्यक्षतो दृष्टः तत्सम्बद्धः वह्निः अप्रत्यक्षोऽपि इदानीम् अस्माभिः ऊह्यते अज्ञादिज्ञानम् अनुमितिः तत्र पर्वते अग्निरस्ति इति यज्ञानं वर्तते तद् अनुमितिः तत्कारणं धूमादिज्ञानम् एवञ्च धूमज्ञानं धूमस्य परामर्शविषयकज्ञानम् अनुमानम् इत्युच्यते तेन जायमानं वह्निविषयकज्ञानम् अनुमितिरित्युच्यते एवञ्च पर्वतो वह्निमान् धूमात् इत्यत्र पर्वतः पक्षः अप्रत्यक्षः वह्निः साध्यः तस्य धूमः हेतुः इति कृत्वा पर्वतो वह्निमान् इति ज्ञानम् अनुमितिः तस्य कारणीभूतं ज्ञानं धूमात् इति धूमविषयकपरामर्शज्ञानं तद् अनुमानम् आहत्य अनुमानस्य आकारः पर्वतो वह्निमान् धूमात् इति शम् श्रीगुरुभ्यो नमः।